प्राणाय इदमग्ने प्राणाय नमः। ओम पूर्वाय प्राणाय इदम प्राणाय नमः। ओम शरादित्याय व्यानाय इदम आदित्याय व्यानाय नमः। ओम भूर्भुवः स्वरग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्यः इदमग्निवायुवादित्येभ्यः प्राणापानव्यानेभ्यः नमः। ओम आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवः स्वरों स्वाहा। ओम यामेदां देवगणा पितरश्चोपासते तया मामत्रमेदयान् मेधाविनं कुरु स्वाहा। ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्न आशुव स्वाहा। ओम अग्ने नय सुप्रताराय अस्मान् विश्वानि देव वयुनानि विद्वान् योदास्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम स्वाहा। अब गायत्री मंत्र की आहुति देंगे। तो गायत्री मंत्र लगभग सबको याद होगा। બધાને આવડે છે? બપોરે ઓછો જમ્યા છે, હા નથી બોલતા કે ના નથી બોલતા? તો થોડા ગાયત્રી મંત્ર ના આવડતો હોય તો આજે લાલ ખંભા ઉપર ઉપવસ્ત્ર પડે છે એમાં